श्रेष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतमनाय नमो नमोन्मनाय नमः घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अभ्यायजस्य मेघदेव श्रुतश्लो मरुष्ण्यो भावाजस्य सन्दते दिग्रावन्नो गारिशं विष्णोरस्वस्य वाजिनः सुरभिर्मुखागरध्वनाय हुमोसुतारिषतुः ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यो दोदयवे नमः नमस्ते अस्तु तन्मने बाहुभ्यां उदरे नमः यादयोश्वरमाश्वं बभूवते नमो शिवासरभ्यायादपदयानो भ्रमणयाय ते रुद्रैवातनो रघोरावापकाशिने यानस्तनु भाषन्तमयः गिरिशन्तामिजवाकशे यामिषुं गिरिशन्तास्ते विपर्यस्तते शिवाङ्घ्रित्रधां पुरुहायैकंसे पुरुषो जगतो బయట ఒకటి జంకాన వడిసి ఒకటి లుంగి వరవాలి उदयनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अदो ये अस्य दद्मानोऽहं तेभ्यो गरं नमः प्रमुञ्चदन्धनस्वाभयोर्हात्म्योर्षां याश्च ते अस्त्रिजवः राधा भगवो पावदद्यदनुष्वगं सहस्राक्षाय तेषुते दिशेर्धानां मुखाशिभो न सुमना भव विद्याधनुक्कवर्धिनो विशल्यो वानवः कुमुतानि षण्णस्ये जवापुरस्य निषङ्गते यादेतरमेष्टमास्ते बभूवते तनोः तयास्मान् विश्वतस्वमेक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नहतदाय दृष्णवे उभाभ्यां तते नमो भावुभ्यां तवदन्वने परीते तन्मनो एतिरस्मान् रुडक्त विश्वतः अदो येषु दिस्तवारे अस्मन्निधेयेतमो नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिघाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्येर्जाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे जमये नमः शङ्कराय नमस्कराय नमः शिवाय जपतर्हाय च हर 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 नमः सोमाय रुद्राय नमस्ताम्राय रुणाय नमः शङ्गाय देवते नमोग्रहाय भीमाय नमो अग्रे वधाय दूरे वधाय नमः हन्द्रे जानीयसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे जमयोगे नमः शङ्कराय नमस्कराय नमः शिवाय च शिवतर्हाय च नमस्तेभ्याय जगूल्याय नमः पारिहाय वारिहाय नमः प्रतरणाय तोत्तरणाय च नमो आदर्याय लाभ्याय नमः शुष्काय वेन्याय नमः सिकत्याय च प्रवाह्याय च ओम शञ्जमे मयञ्जमे व्रयञ्जमे रुगामश्चमे गामश्चमे सोमनसश्चमे भद्रञ्जमे श्रेयश्चमे वदश्चमे यशश्चमे भगश्चमे द्रविणञ्जमे इन्द्राजमे दत्ताजमे क्षेमश्चमे धृतिश्चमे विश्वञ्जमे महाश्चमे संविश्चमे ज्ञात्रञ्जमे शूश्चमे प्रसूश्चमे धीरञ्जमे लयञ्जमे मृतञ्जमे क्ष्मञ्जमे नामायाश्चमे जीवादुश्चमे दीर्घायुत्मञ्जमे ओम शान्ति शान्ति शान्तिः ओम नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः तोड़ो ఈ చెయ్యి తాకని
त्र्यम्बकं यजामहे सुतं पुष्टिवर्धनं रोहार्गवन्धरान्दन्ति यजामहे सुतं पुष्टिवर्धनं रोहार्गवन्धरा मृत्योर्मुष्यमहामुदा कल्पयामहे गन्धं द्वारम् अधिकरि तद्वारं राजशः नित्यमुष्टां करिष्येश्वरीं सर्वभूतानां दामिदोपत्मयेश्वय कुङ्कुमं काञ्चनं व्योमगां ध्यामिगामशुभो कुबेराक्षितशम्भो अतश्शां प्रयपत्रिं లేదు పూలు పత్రి లేదు దొరకదు ఇప్పుడు कृपां पुष्पं वेदां जावान् कुसुमान् भवते